मयि पञ्चकोशान्तरस्थिता निःसीममहिमा नित्ययौवना मदशालिनी मदघूर्णितरक्ताक्षी मदपाटलगण्डभूः चन्दनद्रवदिग्धाङ्गी चाम्पेयकुसुमप्रिया कुशला कोमलाकारा कुरुकुल्ला कुलेश्वरी कुलकुण्डालया कौलमार्गतत्परसेविता कुमारगणनाथाम्बा तुष्टिः पुष्टिर्मतिधृतिः शान्तिस्वस्तिमती कान्तिर्नन्दिनी विघ्ननाशिनी तेजोवती त्रिनयना लोलाक्षी कामरूपिणी मालिनी हंसिनी माता मलयाचलवासिनी सुमुखी नलिनी शुभ्रू शोभनासुरनायिका कालकण्ठी कान्तिमती क्षोभिणी सूक्ष्मरूपिणी वज्रेश्वरी वामदेवी वयोवस्था विवर्जिता सिद्धेश्वरी सिद्धविद्या सिद्धमाता यशस्विनी विशुद्धिचक्रनिलया रक्तवर्णा त्रिलोचना खट्वाङ्गादिप्रहरणा वदनैकसमन्विता पायसान्नप्रिया त्वस्था पशुलोकभयङ्करी अमृतादिमहाशक्तिसंवृता डाकिनीश्वरी अनाहताब्जनिलया श्यामा भावदनद्वया दंष्ट्रोज्ज्वलाक्षमालादिधरा रुधिरसंस्थिता कालरात्र्यादिशक्त्यौघवृता स्निग्धौदनप्रिया महावीरेन्द्रवरदा राकिन्यम्बा स्वरूपिणी मणिपूराब्जनिलया वदनत्रयसंयुता वज्रादिकायुधोपेता डामर्यादिभिरावृता रक्तवर्णा मांसनिष्ठा गुडान्नप्रीतमानसा समस्तभक्तसुखदा लाकिन्यम्बा स्वरूपिणी स्वाधिष्ठानाम्बुजगता चतुर्वक्त्रमनोहरा स्थूलाद्यायुधसम्पन्ना पीतवर्णातिगर्विता मेघोनिष्ठा मधुप्रीता बन्दिन्यादिसमन्विता दध्यन्नासक्तहृदया काकिनीरूपधारिणी मूलाधाराम्बुजारूढा पञ्चवक्त्रास्थि संस्थिता अङ्कुशादिप्रहरणा वरदादिनिषेविता मुद्गौदनासक्तचित्ता साकिन्यम्बा स्वरूपिणी आज्ञाचक्राब्जनिलया शुक्लवर्णा षडानना मज्जा संस्था हंसवती मुख्यशक्तिसमन्विता हरिद्रान्नैकरसिका हाकिनीरूपधारिणी सहस्रदलपद्मस्था सर्ववर्णोपशोभिता सर्वायुधधरा शुक्लसंस्थिता सर्वतोमुखी सर्वौदनप्रीतचित्ता याकिन्यम्बा स्वरूपिणी स्वाहा स्वधा मतिर्मेधा श्रुतिस्मृतिरनुत्तमा पुण्यकीर्तिः पुण्यलभ्या पुण्यश्रवणकीर्तना पुलोमजार्चिता बन्धमोचनी बन्धुरालका विमर्शरूपिणी विद्या वियदादिजगत्प्रसूः सर्वव्याधिप्रशमनी सर्वमृत्युनिवारिणी अग्रगण्या चिन्त्यरूपा कलिकल्मषनाशिनी कात्यायनी कालहंत्री कमलाक्षनिषेविता ताम्बूलपूरितमुखी डाडिमी कुसुमप्रभा मृगाक्षी मोहिनी मुख्या मृडानी मित्ररूपिणी नित्यतृप्ता भक्तनिधिर्नियन्त्री निखिलेश्वरी मैत्र्यादिवासनालभ्या महाप्रलयसाक्षिणी पराशक्तिः परानिष्ठा प्रज्ञानघनरूपिणी माध्वीपानालसामत्ता मातृका वर्णरूपिणी महाकैलासनिलया मृणालमृदुदोर्लता महनीया दयामूर्तिर्महासाम्राज्यशालिनी आत्मविद्या महाविद्या श्रीविद्या कामसेविता श्रीषोडशाक्षरी विद्या त्रिकूटा कामकोटिका कटाक्षकिङ्करी भूतकमलाकोटिसेविता शिरस्थिता चन्द्रनिभा फालस्थेन्द्रधनुप्रभा हृदयस्तारविप्रक्षा त्रिकोणान्तरदीपिका दाक्षायणी दैत्यहन्त्री दक्षयज्ञविनाशिनी दरान्दोलितदीर्घाक्षी दरहासोज्ज्वलन्मुखी गुरुमूर्तिर्गुणनिधिर्गोमाता गुहजन्मभूः देवेशी दण्डनीतिस्था दहराकाशरूपिणी प्रतिपन्मुख्यरागान्ततिथिमण्डलपूजिता कलात्मिका कलानाथा काव्यालापविनोदिनी सचामररमावाणी सव्यदक्षिणसेविता आदिशक्तिरमेयात्मा परमा पावनाकृतिः अनेककोटिब्रह्माण्डजननी दिव्यविग्रहा। क्लीङ्कारी केवला गुह्या कैवल्यपददायिनी। त्रिपुरा त्रिजगद्वन्द्या त्रिमूर्तिस्त्रिदशेश्वरी। रक्षरी दिव्यगन्धाढ्या सिन्दूरतिलकाञ्चिता। उमा शैलेन्द्रतनया गौरी गन्धर्वसेविता। विश्वगर्भा स्वर्णगर्भा वरदा वागधीश्वरी। ध्यानगम्या परिच्छेद्या ज्ञानदा ज्ञानविग्रहा। सर्ववेदान्तसंवेद्या सत्यानन्दस्वरूपिणी। लोपामुद्रार्चिता लीला क्लुप्तब्रह्माण्डमण्डला। अदृश्यादृश्यरहिता विज्ञात्री वेद्यवर्जिता। योगिनी योगदा योग्या योगानन्दा युगन्धरा। इच्छाशक्तिः ज्ञानशक्तिः क्रियाशक्तिस्वरूपिणी। सर्वाधारा सुप्रतिष्ठा सदसद्रूपधारिणी। अष्टमूर्तिरजा जैत्री लोकयात्रा विधायिनी। एकाकिनी भूमरूपा निर्द्वैता द्वैतवर्जिता। अन्नदा वसुधा वृद्धा ब्रह्मात्मैक्यस्वरूपिणी। बृहती ब्राह्मणी ब्राह्मी ब्रह्मानन्दा बलिप्रिया। भाषारूपा बृहत्सेना भावा भावविवर्जिता। सुखाराध्या सुभकरी शोभना सुलभा गतिः। राजराजेश्वरी राज्यदायिनी राज्यवल्लभा। राजकृपा राजपीठनिवेशितनिजाश्रिता। राज्यलक्ष्मी कोशनाथा चतुरङ्गबलेश्वरी। साम्राज्यदायिनी सत्यसन्धा सागरमेखला। दीक्षिता दैत्यशमनी सर्वलोकवशङ्करी। सर्वार्थदात्री सावित्री सच्चिदानन्दरूपिणी। देशकाला परिच्छिन्ना सर्वगा सर्वमोहिनी। सरस्वती शास्त्रमयी गुहाम्बा गुह्यरूपिणी। सर्वोपाधिविनिर्मुक्ता सदा शिवपतिव्रता। सम्प्रदायेश्वरी साध्वी गुरुमण्डलरूपिणी। कुलोत्तीर्णा भगाराध्या माया मधुमती मही। गणाम्बा गुह्यकाराध्या कोमलाङ्गी गुरुप्रिया। स्वतन्त्रा सर्वतन्त्रेशी दक्षिणामूर्तिरूपिणी। सनकादिसमाराध्या शिवज्ञानप्रदायिनी। कलानन्दकलिका प्रेमरूपा प्रियङ्करी। नामपारायणप्रीता नन्दिविद्यानटेश्वरी। मिथ्या जगदधिष्ठाना मुक्तिदा मुक्तिरूपिणी। लास्यप्रियालयकरी लज्जारम्भादिवन्दिता। भवदा वसुधा वृष्टिः पापारण्यदवानला। दौर्भाग्यतूलवातूला जराध्वान्तरविप्रभा। भाग्याभिचन्द्रिका भक्तचित्तकेकिघना घना। रोगपर्वतदम्भोळिर्मृत्युदारुकुठारिका। महेश्वरी महाकाली महाग्रासा महाशना। अपर्णा चण्डिका चण्डमुण्डासुरनिषूदिनी। क्षराक्षरात्मिका सर्वलोकेशी विश्वधारिणी। त्रिवर्गदात्री सुभगा त्रयम्बका त्रिगुणात्मिका। स्वर्गापवर्गदा शुद्धा जपा पुष्पनिभाकृतिः। ओजोवती द्युतिधरा यज्ञरूपा प्रियव्रता। दुराराध्या दुराधर्षा पाटली कुसुमप्रिया। महती मेरुनिलया मन्दारकुसुमप्रिया। वीराराध्या विराड्रूपा विरजा विश्वतोमुखी। प्रत्यक्रूपा पराकाशा प्राणदा प्राणरूपिणी। मार्ताण्डभैरवाराध्या मन्त्रिणी न्यस्तराज्यभूः। त्रिपुरेशी जयत्सेना निस्त्रैगुण्या परापरा। सत्यज्ञानानन्दरूपा सामरस्य परायणा। कपर्दिनी कलामाला कामधुक्कामरूपिणी। कलानिधिः काव्यकला रसज्ञा रससेवधिः। पुष्टा पुरातना पूज्या पुष्करा पुष्करेक्षणा। परं ज्योतिः परं धाम परमाणुः परात्परा। पाशहस्ता पाशहन्त्री परमन्त्रविभेदिनी। मूर्ता मूर्ता नित्यतृप्ता मुनिमानसहंसिका। सत्यं व्रता सत्यरूपा सर्वान्तर्यामिनी सती। ब्रह्माणि ब्रह्मजननी बहुरूपा बुधार्चिता। प्रसवित्री प्रचण्डाज्ञा प्रतिष्ठा प्रकटाकृतिः। प्राणेश्वरी प्राणदात्री पञ्चाशत्पीठरूपिणी। विशृङ्खला विविक्तस्था वीरमाता वियत्प्रसूः। मुकुन्दा मुक्तिनिलया मूलविग्रहरूपिणी। भावज्ञा भवरोगघ्नी भवचक्रप्रवर्तिनी। छन्दस्सारा शास्त्रसारा मन्त्रसारा तलोदरी। उदारकीर्तिरुद्दाम वैभवा वर्णरूपिणी जन्म मृत्युजरा तप्त जन विश्रान्तिदायिनी सर्वोपनिषदुद्घृष्टा शान्ततीतकलात्मिका गम्भीरा गगनान्तस्था गर्विता गानलोलुपा कल्पनारहिता काष्ठा कान्ता कान्तार्थविग्रहा कार्यकारणनिर्मुक्ता कामकेलितरङ्गिता कनककनकताटङ्का लीला विग्रहधारिणी अजाक्षय विनिर्मुक्ता मुग्धा क्षिप्रप्रसादिनी अन्तर्मुखसमाराध्या बहिर्मुखसुदुर्लभा त्रयी त्रिवर्गनिलया त्रिस्था त्रिपुरमालिनी निरामया निरालम्बा स्वात्मा रामा सुधा श्रुतिः संसारपङ्कनिर्मग्नसमुद्धरणपण्डिता यज्ञप्रिया यज्ञकर्त्री यजमानस्वरूपिणी धर्माधाराधनाध्यक्षा धनधान्यविवर्धिनी विप्रप्रिया विप्ररूपा विश्वभ्रमणकारिणी विश्वग्रासा विद्रुमाभा वैष्णवी विष्णुरूपिणी अयोनिर्योनिनिलया कूटस्था कुलरूपिणी वीरगोष्ठी प्रिया वीरा नैष्कर्म्यानादरूपिणी विज्ञानकलना कल्या विदग्धा बैन्दवासना तत्त्वाधिका तत्त्वमयी तत्त्वमर्थस्वरूपिणी सामगानप्रिया सौम्या सदाशिवकुटुम्बिनी सव्यापसव्यमार्गस्था सर्वापद्विनिवारिणी स्वस्था स्वभावमधुरा धीरा धीरसमर्चिता चैतन्यार्घ्यसमाराध्या चैतन्यकुसुमप्रिया सदोदिता सदा तुष्टा तरुणादित्यपाटला दक्षिणा दक्षिणाराध्या दरस्मेरमुखाम्बुजा कौलिनी केवलानर्घकैवल्यपददायिनी स्तोत्रप्रिया स्तुतिमती श्रुतिसंस्तुतवैभवा मनस्विनी मानवती महेशी मङ्गलाकृतिः विश्वमाता जगद्धात्री विशालाक्षी विरागिणी प्रगल्भा परमोदारा परामोदा मनोमयी व्योमकेशी विमानस्था वज्रिणी वामकेश्वरी पञ्चयज्ञप्रिया पञ्चप्रेतमञ्चाधिशायिनी पञ्चमी पञ्चभूतेशी पञ्चसंसोपचारिणी शाश्वती शाश्वतैश्वर्या शर्मदा शम्भुमोहिनी धराधरसुता धन्या धर्मिणी धर्मवर्धिनी लोकातीता गुणातीता सर्वातीता शमात्मिका बन्धूककुसुमप्रक्षा बाला लीला विनोदिनी सुमङ्गली सुखकरी सुवेशाढ्या सुवासिनी सुवासिन्यर्चन प्रीता शोभना शुद्धमानसा बिन्दुतर्पण सन्तुष्टा पूर्वजा त्रिपुराम्बिका दशमुद्रा समाराध्या त्रिपुरा श्रीवशङ्करी ज्ञानमुद्रा ज्ञानगम्या ज्ञानज्ञेयस्वरूपिणी योनिमुद्रा त्रिखण्डेशी त्रिगुणाम्बा त्रिगोणगा अनघाद्भुतचारित्रा वाञ्छितार्थप्रदायिनी अभ्यासातिशयज्ञाता षडध्वातीतरूपिणी अव्याजकरुणामूर्तिरज्ञानध्वान्तदीपिका आबालगोपविदिता सर्वानुल्लङ्घ्यशासना श्रीचक्रराजनिलया श्रीमत्त्रिपुरसुन्दरी श्रीशिवा शिवशक्त्यैक्यरूपिणी ललिताम्बिका। एवं श्रीललिता देव्याः नाम्नां साहस्रकं जगुः। इति श्रीब्रह्माण्डपुराणे उत्तरखण्डे श्रीहयग्रीव अगस्त्य संवादे श्रीललिता रहस्यनाम साहस्रस्तोत्रकथनं नाम द्वितीयोऽध्यायः समाप्तः।